भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीय संस्कृत संस्थानस्य वेदव्यास परिसरे व्याकरण विभागे अध्यापकः अस्मि। अधुना अहं नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति सूत्रमधिकृत्य अत्र किञ्चित् प्रतिपादयितुम् इच्छामि। विषयप्रवेशात् प्राक् सूत्रेण अनेन प्रतिपादनीये विषये ईषत् परिचयं ददामि। अनेन सूत्रेण स्थानिवद्भावस्य निषेधः विधीयते। प्राप्तिपूर्वको हि निषेधः भवति। अतः अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवद्भावे प्राप्ते तस्य निषेधः क्रियते अनेन सूत्रेण। स्थानिवद्भावविधायकं सूत्रं तु द्वयं वर्तते, स्थानिवदादेशोऽन्विधौ अचः परस्मिन् पूर्वविधौ इति। तयोर्वैलक्षण्यं च पूर्वं प्रतिपादितं। तत्र अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवद्भावे प्राप्ते तस्य निषेधः अनेन सूत्रेण क्रियते। तत्र क्रमशः केषु केषु विधिषु स्थानिवद्भावस्य निषेधो भवति, तत्प्रयोजनं किम् इति उदाहरणरूपेण प्रतिपाद्यते। तत्र दीक्षितशब्दरत्नकारयोर्मतभेदः क्वचित् उदाहरणेषु वर्तते, तं विषयमधिकृत्य प्रतिपादयामि। ततः परं विधिशब्दः भावसाधनो वा कर्मसाधनो वा इति विचारः। भावसाधन एव अयं विधिशब्दः इति स्वीकृते सति पदान्तस्य विधिः, पदान्तविधिः इत्यत्र कर्मणि षष्टिः भवति, तेन पदान्तकर्मकविधौ स्थानिवद्भावस्य निषेधप्रवृत्तिर्भवति। तेन वृक्षौ इत्यत्र बकारलोपो वार्यते इति दीक्षितस्य आशयः। तस्मिन् उदाहरणे दीक्षितशब्दरत्नकारयोः मतभेदश्च प्रदर्श्यते च। एते विषयाः अत्र पाठे निरूपणीयाः अंशाः वर्तन्ते। इत ऊर्ध्वं विषयमधिकृत्य अग्रे पश्यामः। नपदान्तद्विर्वचनवरेयलोप स्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति हि सूत्रं। द्विपदात्मकमिदं सूत्रं। न इत्येकं पदम्, अवशिष्टम् अपरम्। अचः परस्मिन् पूर्वविधौ इतीदं सम्पूर्णं सूत्रम् अनुवर्तते। स्थानिवद् आदेशः इति पदद्वयं च अनुवर्तते स्थानिवदादेशोऽनल्विधौ इत्यस्मात् सूत्रात्। अनेन सूत्रेण स्थानिवद्भावस्य निषेधः क्रियते। अचः परस्मिन् पूर्वविधौ इति सूत्रेण प्राप्तं स्थानिवद्भावं निषेधति इदं सूत्रम्। परनिमित्तजादेशस्य स्थानिवद्भावो विधीयते। स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य कार्ये कर्तव्ये अचः परस्मिन् पूर्वविधौ इति सूत्रेण। नपदान्तसूत्रस्य अर्थस्तु स्थानिभूतादचः पूर्वस्य यदि पदान्तदित्वादीनि कार्याणि प्रवर्तेरन् तर्हि परनिमित्तजादेशः न स्थानिवत् इति अर्थः भवति। एवं च पदान्तादिषु कार्येषु कर्तव्येषु परनिमित्तजादेशः स्थानिवद्भावं न लभते इति यावत्। पदान्तञ्च द्विर्वचनञ्च वरे च यलोपश्च स्वरश्च सवर्णश्च अनुस्वारश्च दीर्घश्च जश्च चर्च एतेषां द्वन्द्वः पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरः। पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरां विधिः पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिः। तेषु पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इति अत्र विग्रहः बोध्यः। अत्र विधिशब्दः भावसाधनः। वि इत्युपसर्गपूर्वकात् डुधाय धारणपोषणयोः इत्यस्मात् धातोः भावे अर्थे उपसर्गे घोक्किः इति सूत्रेण किप् प्रत्यये विधिशब्दः निष्पन्नः। भावे अर्थे तत्र प्रत्ययविधानात् विधिशब्दस्य विधानम् इत्यर्थः। विधिशब्दस्य कृदन्तत्वात् कृदन्तेन योगे कर्मणि षष्ट्याः विधानात् कर्तृकर्मणो कृति इति सूत्रेण पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चराम्
इत्यत्र कर्मणि षष्ठी बोध्या न तु संबंधार्थे षष्ठी बोध्या। अत्र अस्मिन् पदे वरे इति वरच प्रत्ययस्य एकदेशस्य वर इत्यस्य सप्तम्येकवचनमिति बोध्यम्। तेन वरच प्रत्यये परे इत्यर्थः ग्राह्यः। तथा च पदान्तकर्मकविधौ द्वित्वकर्मकविधौ वरच प्रत्यय निमित्तक कार्य कर्मकविधौ यलोपकर्मकविधौ स्वरकर्मकविधौ परसवर्णकर्मकविधौ अनुस्वारकर्मकविधौ दीर्घकर्मकविधौ जस्त्वकर्मकविधौ चर्त्वकर्मकविधौ च परनिमित्तजादेशः न स्थानिवत् इत्यर्थः सिध्यति। अत्र प्रबन्धे एतेषु विधिषु कर्तव्येषु स्थानिवद्भावप्रतिषेधेन किं प्रयोजनं केषां लक्ष्याणां सिद्धिः इति सोदाहरणं प्रतिपाद्यते मया। अत्र सूत्रे विधिशब्दः भावसाधनः इति पूर्वं प्रतिपादितं। तेन पदान्तस्य विधिः इत्यत्र कर्मार्थे षष्ट्या प्रवर्तनात् पदान्तकर्मकविधौ परनिमित्तजादेशः न स्थानिवदित्यर्थः लभ्यते। पदान्तकर्मकविधिः इत्यस्य पदान्ते यत्किञ्चित् कार्यम् इत्यर्थः। अत्र एतादृशार्थलाभेन पदान्ते यत्किञ्चित् कार्ये कर्तव्ये स्थानिवद्भावनिषेधेन पदान्तस्य यत्किञ्चित् कार्ये कर्तव्ये स्थानिवद्भावः सिध्यति। अत्र उदाहरणेन स्पष्टं भवति को भेदः अनयोः अर्थयोः। पदान्ते यत्किञ्चित् कार्ये कर्तव्ये स्थानिवद्भावनिषेधः, पदान्तस्य यत्किञ्चित् कार्ये कर्तव्ये तु न स्थानिवद्भावनिषेधः अपि तु स्थानिवद्भावः भवति। एवं तेन पदान्तकर्मकविधावेव स्थानिवद्भावप्रतिषेधात् पदान्तसम्बन्धिविधौ स्थानिवद्भावः सिध्यति। तेन वृक्षौ इत्यत्र लोपो व्योर्वलि इति सूत्रेण वलोपः वार्यते। लोपस्य पदान्तकर्मकविधित्वाभावात् अपि तु पदान्तसम्बन्धिविधित्वात् तत्र स्थानिवद्भावप्रवृत्त्या वृक्षौ इत्यत्र वलोपः वार्यते। वृक्षौ इति अभीष्टं सिध्यति इति दीक्षितः। परन्तु अत्र शब्दरत्नकारस्तु दीक्षितेन प्रदर्शिते अस्मिन् उदाहरणे विप्रतिपद्यते, तदेतदग्रे निरूप्यते। आदौ भावसाधनपक्षस्वीकारे पदान्तस्य विधिः इत्यत्र कर्मणि षष्ट्याः सम्भवात् तेन वृक्षौ इत्यत्र लोपो व्योर्वलि इति लोप इति वलोपः कथं न इत्यमुम् अंशमधिकृत्य प्रतिपाद्यते अत्र। वृक्षं वेति इति वृक्षवीः अथवा वृक्षं वाति इति वृक्षवाः उपपदसमासोऽत्र बोध्यः। वृक्ष अम् इति कर्मवाचके उपपदे वी अथवा वा धातोः क्विपि उपपदसमासे क्विपः लोपे सुब्लुकि वृक्षवी अथवा वृक्षवा इति प्रातिपदिकं निष्पद्यते। ततः सुपि वृक्षवीः अथवा वृक्षवाः इति रूपं ततः वृक्षवी अथवा वृक्षवा इत्यस्मात् प्रातिपदिकात् धात्वर्ते तमाचष्टे तत्करोति तदाचष्टे इति वार्तिकेन तमाचष्टे वृक्ष वाम आचष्टे वृक्षवीम आचष्टे इत्यर्थे निच् प्रत्ययः भवति। वृक्षवी निच् वृक्षवा निच् इति जाते। ततः कर्तरि ततः तस्मात् निजन्तात् कर्तरि विच् प्रत्यय क्रियते। तथा सति वृक्षवी ई विच् अथवा वृक्षवा ई विच् इति स्थितिः भवति। एवं स्थिते सति निचं निमित्तीकृत्य तेः लोपे वृक्षौ ई विच् इति जाते अथवा वृक्षौ ई इति जाते विचं निमित्तीकृत्य नेः लोपे विचश्च सर्वस्य लोपे वृक्षौ इति रूपं सम्पन्नं। परन्तु अत्र निलोपोत्तरं विचः लोपात् प्राक् वृक्षौ विच् इति स्थिते वल्परकत्वात् वृक्षौ इत्यत्र लोपयो व्योर्वलि इति सूत्रेण वकारस्य लोपः प्राप्तः। विच् तु लुप्तः, तर्हि अत्र नेः वा धातोः अन्तिमावयवस्य टेः ईकारस्य आकारस्य वा स्थानिवद्भावेन उपस्थितत्वात् निच तिसम्यकेन व्यवधानात् वल्परकत्वाभावात् वृक्षौ इत्यत्र वकारस्य लोपो नास्ति, नात्र स्थानिवद्भावप्रतिषेधः भवति, अपि तु स्थानिवद्भावः क्रियते वलोपे कर्तव्ये। अत्र नपदान्तद्विर्वचनवरेयलोप इति सूत्रेण स्थानिवद्भावप्रतिषेधः नास्ति वलोपस्य पदान्तकर्मकविधित्वाभावात्। पदान्तकर्मकविधौ एव स्थानिवद्भावप्रतिषेधः।
बलोपस्य पदान्तकर्मक विधित्वा भावात् नात्र स्थानिवद् भाव निषेधः अपितु स्थानिवद् भावः प्रवर्तते लुप्तः यः टिसम्यकः ईकारः अथवा आकारः तयोः वर्णयोः स्थानिवद् भावेन विचपरकत्वा भावात् अव्यवहितपरकत्वा भावात् तत्र लोपो व्योर्वली इति सूत्रेण प्राप्तस्य वकारस्य लोपस्य वारणं क्रियते एतत् प्रयोजनं तु विधिशब्दस्य भावसाधनत्वाङ्गीकारेणैव सिध्यति विधिशब्दस्य भावसाधनेन कर्मणि षष्ट्याः समासाच्च सिध्यति इति दीक्षितस्य आशयः यदि तत्र कर्मसाधनश्चेत् तर्हि पदान्तस्य विधिः पदान्तविधिः इत्यत्र कर्मणि षष्ट्या असम्भवात् सम्बन्धार्थे षष्ट्याः सम्भवात् पदान्तसम्बन्धिविधौ स्थानिवद्भावस्य प्रतिषेधः इत्यर्थलाभात् अत्रापि वलोपस्यापि पदान्तसम्बन्धिविदित्वात् अत्र स्थानिवद्भावनिषेधे प्राप्ते वल्परकत्वं वर्तते विच्प्रत्ययस्य वकारस्य अव्यवहितपरत्वं प्रातिपदिकावयस्य वकारस्य सम्पन्नमिति कारणात् वृक्षवित्यत्र वकारलोपः प्रवर्तते एव तर्हि अनिष्टं स्यात् वृक्षविदिष्टं रूपं न स्यात् अतः विधिशब्दः भावसाधन इति स्वीकृतः येन पदान्तस्य इत्यत्र कर्मणि षष्ठी सिध्यति तेन पदान्तकर्मकविधौ स्थानिवद्भावप्रतिषेधः इत्यर्थः सिध्यति बलोपस्य पदान्तकर्मकविदित्वाभावात् पदान्तसम्बन्धिविदित्वात् तत्र स्थानिवद्भावप्रतिषेधाभावे अर्थात् स्थानिवद्भावे प्रवृत्ते सति टिसम्यकयोः आकारीकारयोर् लुप्तयोः स्थानिवद्भावेन तत्र सत्त्वमादाय वलः व्यवधानात् वल्वर्णस्य व्यवधानेन उपस्थितत्वात् तत्र वकारस्य लोपो वार्यते इति दीक्षितः अभिप्रैति तदेतदुक्तं ग्रन्थकारेण मूले पदस्य चरमावयवे इति पदान्तस्य विधिः इत्यत्र कर्मणि षष्ट्या स्वीकारात् अयमर्थः लब्धः पदस्य चरमावयवे इति वृक्षं वेति इति वृक्षवीः बाति इति वृक्षवाः तमाचष्टे वृक्षौ विच्य अत्र विच् प्रत्यय क्रियते वृक्षवी शब्दात् वृक्षवा शब्दात् निजन्तात् आचक्षणार्थ निजन्तात् विच् प्रत्ययः विच् निचं निमित्तीकृत्य टेहे लोपः विचं निमित्तीकृत्य निचः लोपः इह लोपो व्योर्वलि इति वलोपो न स्थानिवत्वात् अर्थात् स्थानिवत्वात् इत्यस्य टिसम्यकयोः टिसम्यकः यः ईकारः अथवा आकारः तयोः स्थानिवत्वात् अत्र वलोपो न इति तात्पर्यम् न च नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विदिषु इति निषेधः इह विधेयस्य लोपस्य पद अनवयवत्वात् पदान्तस्य स्थाने विधौ नेति व्याख्याने तु नेदं सिद्ध्येत् इति इदमेव तात्पर्यं पदान्ते कार्ये कर्तव्ये एव स्थानिवद्भावस्य प्रतिषेधः पदान्तस्य कार्ये कर्तव्ये तु स्थानिवद्भावप्रतिषेधो न अपि तु स्थानिवद्भावः प्रवर्तते पदान्ते कार्यप्रवृत्तिरित्युक्ते कार्यकरण कार्यप्रवृत्त्युत्तरं यत् कार्यं प्रवृत्तं तस्य पदान्तत्वव्यवहारः भवेत् इदानीम् अत्र बकारस्य लोपे कृते पदान्ते कः अस्ति इति प्रश्ने अकारः अस्ति इति समाधानं भवति न तु लोपः अस्ति इति च लोपः पदान्तस्थाने प्रवर्तमानः विधिः न तु पदान्तत्वेन प्रवर्तमानः विधिः नास्ति इति वैलक्षण्यम् आयाति अतः पदान्तकर्मकविधौ स्थानिवद्भावप्रतिषेधः न तु पदान्तस्य स्थाने प्रवर्तमाने विधौ स्थानिवद्भावः निषेधः न अपि तु स्थानिवद्भाव एव तदुपरि अत्र ग्रन्थकृत आक्षेपकृतः वृक्षव व इति स्थिते वकारस्य लोपः आशङ्कितः पदान्तस्य स्थाने वलोपप्रवृत्त्या स्थानिवद्भावनिषेधः प्रवृत्त्या अर्थात् स्थानिवद्भावप्रवृत्त्या लोपः वारितः तदसत् यतः अत्र वृक्षौ इत्यस्य पदसंज्ञा दुर्लभा निचिपरे इष्ठवद्भावेन भसंज्ञाया सत्वात् प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति वार्तिकेन निच् प्रत्यये परे इष्ठन् प्रत्यये परे यानि कार्याणि तानि कार्याण्यत्रापि अतिदिश्यन्ते आचक्षणार्थक निचिपरे एवं च निचिपरे इष्ठवद्भावेन भसंज्ञाया सत्वात् इति किञ्च तत्करोति तदाचष्टे इति वार्तिकेन यः निच् प्रत्ययः सः प्रातिपदिकादेव प्रवर्तते इति कारणात् तत्र वृक्षवित्यत्र पदत्वं दुर्लभम् इति चेत् न
सुबन्ताण्णिच इति हरदत्तमते अन्तर्वर्तिसुभा पदत्वम् अस्त्येव। नापि निचः स्थानिवत्वात् इष्ठवद्भावेन भत्वम्, नेहे तत्र लुप्तत्वात्। स्थानिवद्भावेन नेहे तत्र सत्वात् भत्वम् तत्र दुर्वारमिति चेत्न। बसम्याया अल्विधित्वात् स्थानिवद्भावस्य च तत्र न प्रसक्तिः। तदुक्तं मूले सुबन्ताण्णिच इति हरदत्तादिमते अन्तर्वर्तिसुभा पदत्वात् न च इष्ठवद् इत्यतिदिष्टेन निचि भत्वेन पदत्वभादः नेहे लुप्तत्वात् न च प्रत्ययलक्षणं वर्णाश्रयत्वात् इति। तदेव तात्पर्यम्। अत्र पदसंज्ञा सुबन्ताण्णिच इति हरदत्तमते अन्तर्वर्तिसुभा तत्र पदत्वं वर्तते एव। नापि इष्टवद्भावेन भसंज्ञायास्तत्र प्राप्तिः, निच् प्रत्ययः त्वरत्र नास्ति। स्थानिवद्भावेन च तत्र नित्वस्य सत्वम् उपपादयितुं न शक्यते। भसंज्ञायाः वर्णनिमित्तकत्वात् वर्णाश्रयत्वात् तस्मिन् कर्तव्ये लुप्तस्य निप्रत्यस्य स्थानिवद्भावेन तत्र सत्वम् उपपादयितुम् अशक्यमेव। अत्र मूले न च प्रत्ययलक्षणं वर्णाश्रयत्वात् इति पङ्क्तिः वर्तते। तस्य शब्दरत्नकारस्तु प्रत्ययलक्षणशब्दस्य स्थानिवद्भावः इत्येवं व्याचख्यौ, न तु प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रेण प्रत्ययलक्षणमिति। वर्णाश्रयत्वादिति शब्दस्य च अल्विधित्वादिति व्याख्यानम् अकरोत्। न तु वर्णाश्रये नास्ति प्रत्ययलक्षणमिति परिभाषया प्रत्ययलक्षणनिषेधः इति। एतादृश अर्थवर्णनेन वर्णने कारणं किम् इति चेत्, प्रत्ययलक्षणसूत्रं तु भाष्यकृत प्रत्ययस्य यत्र असाधारणं रूपमाश्रियते तत्रैव प्रत्ययलक्षणम् इति नियमार्थत्वं प्रतिपादितं वर्तते प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रस्य। अतः तस्य नियमार्थत्वं व्यवस्थापितं। प्रकृते प्रत्ययस्य असाधारणं रूपमाश्रित्य कार्यस्य अप्रवृत्त्या न तत्र प्रत्ययलक्षणसूत्रस्य प्रवृत्तिः। अतः मूलोक्तप्रत्ययलक्षणशब्दस्य स्थानिवद्भावम् इत्यर्थः वर्णितः, स्थानिवद्भावः इत्यर्थः वर्णितः, वर्णाश्रयत्वाद् इत्यस्य अल्विधित्वाद् इत्यर्थः वर्णितः। एवञ्च न अत्र स्थानिवद्भावस्य प्रसक्तिः वर्णाश्रयत्वात् अल्विधित्वात् इति तात्पर्यम्। एवञ्च भसंज्ञायाः अल्विधित्वात् तत्र तस्मिन् कर्तव्ये भसंज्ञायां कर्तव्यायां तत्र निलोपस्य स्थानिवद्भावो न भवति इति तात्पर्यम्। एवञ्च अत्र पदत्वं सुलभमेव, तर्हि पदान्तस्य स्थाने प्रवर्तमानः अयं विधिः, अतः स्थानिवद्भावप्रतिषेधो न, अपि तु स्थानिवद्भावः प्रवर्तते। ईकारस्य वा आकारस्य वा तत्र उपपादयितुं शक्यते, तेन वल्परकत्वाभावात् वकारस्य लोपो वार्यते इत्येवं समाधानम् उक्तम्। वृक्षौ इत्यत्र पदान्तकर्मकविदित्वाभावात् लोपस्य स्थानिवद्भावनिषेधः अप्रवृत्त्या स्थानिवद्भावप्रवृत्त्या बलोपः वार्यते इति विधिशब्दस्य भावसाधनत्वेन प्रयोजनमुक्तं दीक्षितेन, तन्न युक्तम्। अत्र विषये शब्दरत्नकृत विप्रतिपद्यते। तत्कारणं तु तत्करोति दाचष्टे इत्यनेन यः णिच् सः प्रत्ययः प्रातिपदिकादेव न सुबन्तात्। अयं पक्षः सुबन्ताड्णिच् इत्ययं पक्षः न सूत्रवार्तिकभाष्यसम्मतः इति प्रातिपदिकादेव तदुत्पत्तौ पदत्वं तत्र सर्वथा दुर्लभम्। किञ्च यनः पदान्ताः न सन्ति इति भाष्यवचनात् वृक्षौ इत्यादीनां शब्दानाम् अनभिधानमेव, अर्थात् पदान्ते यन्वर्णाः नैव भवन्ति इति। यन्वर्णविशिष्टपदान्ते यन्वर्णानाम् उपलब्धिः कदापि न, तादृशपदं नास्त्येव यस्मिन् पदे अन्ते यन्वर्णाः भवन्ति इति तात्पर्यम्। अतः वृक्षौ इति तादृशं पदं वर्तते यत्र यन् अस्ति चेत् तादृशानां शब्दानाम् अनभिधानमेव बोध्यम्। अतः पदान्तकर्मकविधौ स्थानिवद्भावनिषेधप्रवृत्तेः पदान्तस्य स्थाने विधौ स्थानिवद्भावप्रवृत्तेः तद्व्यतिरिक्तमुदाहरणं वदति शब्दरत्नकृत्। तद्धि एषो यन् हसति इति, यन् इति इणगतौ धातोः शतरि प्रथमाविभक्त्येकवचने रूपम्। वाक्यसंस्कारपक्षे एष सु यत् सु इत्यवस्थायाम् एतत्तदो सुलोपो अकोरणैसमासे हलि इति सूत्रेण सुलोपः प्राप्ताः हल्परकत्वात्। अत्र सुलोपस्य पदान्तकर्मकविदित्वाभावात् पदस्य चरमावयवे प्रवर्तमानकार्याभावात् स्थानिवद्भावनिषेधो न प्रवर्तते, अपि तु स्थानिवद्भावः प्रवर्तते। तेन यत् सु इत्यत्र यकारस्य स्थानिवद्भावेन इत्वम् अतिदिश्य
हल्परकत्वाभावात् सुलोपः वार्यते। तत्रैव एषरु यत् सु इति स्थिते रुत्वस्य हशिच इति सूत्रेण उत्त्वं प्रवर्तते। तत्र हश्प्रत्याहारान्तर्भूत यकारपरकत्वात्, परन्तु यकारस्य स्थानिवद्भावे सति तत्र इत्त्वम् अतिदिश्यते इति कारणात् हश्परकत्वाभावात् उत्त्वं न स्यात्, परन्तु उत्त्वं पदान्तकर्मकविधिः, पदान्ते वर्तमानस्य वर्णस्य क्रियमाणं कार्यम्। उत्त्वप्रवृत्त्युत्तरम् उकारे च पदान्तत्वधर्मः उपलभ्यते च, एवं च उत्त्वं पदान्तकर्मकविधिः भवति। अतः एषोयन् हसति इत्यत्र उत्त्वस्य पदान्तकर्मकविधित्वात् स्थानिवद्भावप्रतिषेधो भवति। उत्त्वस्य पदान्तकर्मकविधित्वात् पदस्य चरमावयवे प्रवर्तमानकार्यत्वात् तस्मिन् च कर्तव्ये स्थानिवद्भावनिषेधप्रवृत्त्या यकारे स्थानिवद्भावस्य निषेधात् यकारे इत्त्वस्य अतिदेशो नास्ति। अशन्तर्भूत यकारपरकत्वात् उत्त्वस्य प्रवृत्तौ न किञ्चित् बाधकं च भवति अत्र। अतः एषो यन् हसति इति रूपसिद्धिः विधिशब्दस्य भावसाधनपरत्वे प्रयोजनत्वेन वक्तव्यमिति शब्दरत्नकृतः आशयः। एवं च इत ऊर्ध्वं प्रत्येकं विधेः स्थानिवद्भावनिषेधस्य उदाहरणं प्रदर्श्यते। आदौ पदान्तकर्मकविधौ स्थानिवद्भावस्य आदौ पदान्तकर्मकविधौ स्थानिवद्भावनिषेधस्य उदाहरणं पश्यामः। कानि सन्ति इत्यत्र यनादेशवारणं प्रयोजनं। किं शब्दात् प्रथमा बहुवचने कानि इति रूपं सिद्ध्यति। किं शब्दस्य प्रथमा बहुवचने किं शब्दात् झस् प्रत्यये कृते कानि इति रूपम्। अस् धातोः लठि प्रथमपुरुष बहुवचने सन्ति इति रूपम्। अस् धातोः प्रथमपुरुष बहुवचने झिप् प्रत्यये कृते शपि शपः अधिप्रभृतिभ्यः शपः इति सूत्रेण लुकि, जेः झोन्तः इति सूत्रेण झस्य अन्तादेशे, अस् अन्ति इति जाते, श्नशोरल्लोपः इति सूत्रेण अस् धातोः अकारस्य लोपे सन्ति इति रूपं सम्पन्नम्। तर्हि कानि सन्ति इत्यत्र अस् धातोः यः अकारः लुप्तः, लुप्तस्य तस्य अकारस्य स्थानिवद्भावेन अच्त्वं तस्मिन् अतिदिश्य कानि इत्यत्र इकारस्य यनादेशः आपादितः। यनादेशस्य पदान्तकर्मकविधित्वात् स्थानिवद्भावनिषेधात् अल्लोपस्य स्थानिवद्भावाभावात् अच् परकत्वाभावात् नात्र यनादेशस्य प्रसक्तिः। एवमेव कौस्तः इत्यत्र अल्लोपस्य स्थानिवत्वमाशङ्क्य औकारस्य आवादेशः आपादितः। आवादेशस्य पदान्तकर्मकविधित्वात् तस्मिन् कर्तव्ये स्थानिवद्भावनिषेधात् अल्लोपस्य स्थानिवद्भावाभावात् नात्र औकारस्य आवादेशप्रवृत्तिः। एवं च इदं पदान्तकर्मकविधौ स्थानिवद्भावनिषेधस्य प्रयोजनं। कानि सन्ति कौस्तः इति अभीष्टरूपसिद्धिः। अथ द्वितीयम् उदाहरणम्। द्वित्वे कर्तव्ये च परनिमित्तजादेशस्य स्थानिवद्भावो निषिध्यते अनेन सूत्रेण। तदुदाहरणं तु सुद्धुध् युपास्यः इति। सुधि उपास्यः इति स्थिते यनादेशे सुद्धिपास्यः इति जाते। अचः परस्य यरः द्वे वा स्तः न त्वचि इत्यर्थकेन अणचि च इति सूत्रेण द्वित्वं विधीयते। धकारस्य द्वित्वं प्रवर्तते अत्र। परन्तु यनादेशस्य स्थानिवद्भावमादाय अच् परत्वात् धकारस्य द्वित्वं मास्तु इत्याशङ्का अत्र। परन्तु द्वित्वे कर्तव्ये स्थानिवद्भावनिषेधात् यकारे स्थानिवद्भावस्य निषेधात् इत्वातिदेशाभावात् अच् परकत्वाभावात् हल् यकारः एव तत्र परत्र वर्तते इति कारणात् हल् परकत्वाद् यकारपरकत्वाद् धकारस्य द्वित्वप्रवृत्तौ न काचित् क्षतिः वर्तते। तर्हि सुधुध् युपास्यः इत्यत्र धकारस्य द्वित्वे सिद्धे द्विधकारकं रूपं सिद्धं भवति इदं प्रयोजनम् अस्य। अथ तृतीयम् उदाहरणं। वरे परे लोपे कर्तव्ये परनिमित्तजादेशस्य स्थानिवद्भावनिषेधः भवति। अस्य उदाहरणं तु यायावरः इति रूपसिद्धिः। या प्रापणे धातोः यङ् प्रत्यये संयङः इति सूत्रेण द्वित्वे या इति जाते, यश्च यङः इत्यनेन सूत्रेण वरच् प्रत्ययो भवति। यङन्तात् या धातोः वरच् प्रत्ययो भवति। वरच् प्रत्यये कृते या वर इति जाते। वरच् प्रत्ययं निमित्तीकृत्य यङः अकारस्य अतो लोपः इति सूत्रेण लोपः। ततः परं लोपो व्योर्वलि इति सूत्रेण यलोपे या वर इति जाते। अजाद्योः आर्धातुकयोः किङितिटोः परयोः आतः लोपस्यादित्यर्थकेन आतोलोप इति च इति सूत्रेण अल्लोपस्य स्थानिवद्भावमादाय आकारस्य लोपः प्राप्तः अत्र।
परंतु वरच प्रत्यये परे प्रवर्तमाने लोपे कर्तव्ये परनिमित्त अजादेशस्य स्थानिवद् भावनिषेधेन अजाद्यार्धात्क परत्वाभावात् नात्र आकारस्य लोपः। अर्थात यं प्रत्ययावयवः यः आकारः तस्य स्थानिवद् भावमादाय अजाद्यार्धात्क परत्र वर्तते इति आतो लोप इति च इति सूत्रेण या इति उत्तरखंडस्य आकारस्य लोपः आशंकितः तस्य स्थानिवद् भाव निषेधात् अल्लोपस्य स्थानिवद् भाव निषेधात् यं प्रत्ययावयवः यो अकारः अतो लोप इति सूत्रेण लुप्तः तस्य अकारस्य स्थानिवद् भाव निषेधात् अजाद्यार्धात्क परकत्वाभावात् या इति उत्तरखंडस्य आकारस्य लोपो वार्यते अतः यायावरः इति रूपं रूप सिद्ध्यति इति प्रयोजनम्। अतः यलोपे कर्तव्ये परनिमित्त अजादेशस्य स्थानिवद् भाव निषेधः विधीयते। तदुदाहरणं तु यातिः इति रूपसिद्धिः या प्रापणे धातोः यङ् प्रत्ययः संयङो इति सूत्रेण द्वित्वं ततः तिच् तौ च संज्ञायाम् इति सूत्रेण तिच् प्रत्ययः तथा च या याति इति जाते अल्लोपे अतोलोप इति सूत्रेण पुनः यङ् प्रत्ययावयवस्य अकारस्य लोपः यस्य अलः इति सूत्रेण लोपोयोर्वलि इति सूत्रेण यकारस्य लोपः यलोपे च कृते या याति इति जाते तत्र अल्लोपस्य स्थानिवद्भावेन आतोलोप इति च सूत्रेण आकारलोपे या यु ति इति जाते पुनः लोपो योर्वलि इति सूत्रेण यलोपे यातिः इति रूपं सम्पन्नं। बलं तकारं निमित्तीकृत्य यलोपे कर्तव्ये अल्लोपस्य स्थानिवद्भावनिषेधात् वल्परकत्वात् यलोपः सिध्यति। अत्र अत उत्तरखण्डस्य यकारस्य लोपो योर्वलि इति सूत्रेण लोपकृतः तस्य यकारस्य लोपे कर्तव्ये तत्र अल्लोपस्य स्थानिवद्भावे सति यलोपो न स्यात् परन्तु यलोपे कर्तव्ये स्थानिवद्भावस्य निषेधाच्च अत्र अल्लोपस्य स्थानिवद्भावो न तर्हि तिप्रत्ययस्य तकार तिप्रत्ययावयवः तकारः वल् तत्परकत्वं सम्भवति इति यलोपश्च सिध्यति लोपोव्योर्वलि इति सूत्रेण तेन यातिः इति रूपं सम्पद्यते। इतः परं पञ्चमम् उदाहरणं स्वरे कर्तव्ये परनिमित्तजादेशस्य स्थानिवद्भावनिषेधे उदाहरणं चिकीर्षकः इति रूपसिद्धिः भवति अनेन। क्रीधातोः सनि चिकीर्ष इति रूपे जाते चिकीर्ष इति सन्नन्तात् नुलि अनुबन्धलोपे उप्रत्ययस्य अकादेशे चिकीर्ष अक इति जाते अल्लोपे चिकीर्षकः इति रूपं सिद्ध्यति। अत्र लिति च इति सूत्रेण लिति प्रत्यये परे उदात्तस्वरः चिकीर्ष इत्यत्र ईकारस्य सिद्ध्यति। ककारोत्तरस्य ईकारस्य उदात्ते कर्तव्ये सनः अवयवः यः अकारः लुप्तः वर्तते तस्य अकारस्य स्थानिवद्भावे सति ईकारस्य स च उदात्तस्वरः न स्यात्। अतः स्वरे कर्तव्ये स्थानिवद्भावनिषेधात् सनः अकारः यः वर्तते सन्प्रत्ययावयवः यः अकारः यः लुप्तश्च तस्य स्थानिवद्भावो नास्ति अतः यः उदात्तस्वरः चिकीर्ष इत्यत्र ईकारस्य ककारोत्तरवर्ति ईकारस्य सिद्ध्यति इति अभीष्टं रूपं सिद्ध्यति तत्र। अतः ककारोत्तरस्य ईकारस्य उदात्तस्वरः सम्पन्नो भवति। ततः परं सवर्णे अनुस्वारे च कर्तव्ये परनिमित्तजादेशः न स्थानिवत् इति अर्थः लभ्यते तेन शिण्ढी इति रूपं सिद्ध्यति। रौधादिकात् शिश्लुधातोः लोटि मध्यमपुरुषैकवचने इदं रूपं शिश्लुधातोः लोटि मध्यमपुरुषैकवचनविवक्षायां लोटः स्यादेशे शिशु सि इति जाते रुदादिभ्य श्नम् इति सूत्रेण श्नम् प्रत्यये शिणस् सि इति जाते सेर्ह्यपिच्च इति सूत्रेण सेहे ह्यादेशे तस्य ङिद्वद्भावे च कृते श्नशोरल्लोपः इति सूत्रेण श्नमः नकारोत्तरस्य अकारस्य लोपे शिंस् हि इति जाते हुजल्भ्योर्हेर्धिः इति सूत्रेण हेहे धि आदेशे शिंस् धि इति जाते जस्त्वेन शकारस्य डत्वे शिण्ड् धि इति जाते ष्ठुत्वे शिण्ड् ढि इति जाते झरो झरि सवर्णे इति सूत्रेण विकल्पेन डकारलोपे शिन् ढि इति जाते नश्चापदान्तस्य झलि इति सूत्रेण नस्य अनुस्वारे अनुस्वारस्यै परसवर्णः इति सूत्रेण अनुस्वारस्य ढकारसवर्णे नकारे कृते शिण्ढि इति रूपं सम्पन्नं भवति। अत्र उदाहरणे स्थानिवद्भावप्राप्त्या शुण्ढीति रूपासिद्धिः प्रतिपाद्यते।
कथम अत्र नकारस्य अनुस्वारे कर्तव्ये श्नमः लुप्तस्य अकारस्य न स्थानिवद् भावः। अत्र नकारस्य अनुस्वारः भवति नश्च अपदान्तस्य झलि इति सूत्रेण। अपदान्तस्य नस्य मस्य च अनुस्वारस्य झलि परे इति तदर्थः। तर्हि ढकारं झल् झल् झलं निमित्तीकृत्य नकारस्य अनुस्वारः प्राप्तः। यदि श्नमः अकारस्य स्थानिवद् भावः आद्रियते, स्थानिवद् भावेन सत्वं सम्पाद्यते, तर्हि झला झलः अकारेण व्यवहितत्वात् तत्र नकारस्य अनुस्वारो न स्यात्। अतः अत्र नकारस्य अनुस्वारे कर्तव्ये स्थानिवद्भावः निषिध्यते, येन श्नमः अकारस्य लुप्तस्य स्थानिवद्भावो नास्ति। अतः ढकारस्य झल् झलः परकत्वं सम्भवति अत्र नकारस्य, अतः तस्य अनुस्वारश्च सिध्यति इति प्रयोजनम्। एवं श्नमः नकारस्य अनुस्वारोत्तरं तत्रैव अनुस्वारस्य अनुस्वारस्य परसवर्ण इति सूत्रेण परसवर्णः प्राप्नोति। तस्मिन् परसवर्णे च कर्तव्ये श्नमः अवयवः यः अकारः लुप्तः तस्य न स्थानिवद्भावः। यदि तस्य स्थानिवद्भावः स्यात् लुप्तस्य अकारस्य, पुनः अनुस्वारस्य परसवर्णे नत्वं न सिध्यति, यतः यै परकत्वाभावात् ययः अव्यवहितपरकत्वाभावात् अकारेण व्यवधानात्। तथा च अनुस्वारस्य परसवर्णेन नत्वाभावे शिण्ढी इति रूपं न सिध्यति। अतः अनुस्वारे परसवर्णे च कर्तव्ये स्थानिवद्भावनिषेधे उक्ते सति शिण्ढी इति प्रयोजनं सिद्धं भवति। एवं च अनुस्वारे कर्तव्ये स्थानिवद्भावनिषेधस्य प्रयोजनं, परसवर्णे च कर्तव्ये स्थानिवद्भावनिषेधस्य च प्रयोजनम् एकमेव रूपम्, एकमेव उदाहरणम् इति बोध्यम्। परन्तु अत्र च शब्दरत्नकारः पुनः विप्रतिपद्यते दीक्षितात्। परसवर्णे च कर्तव्ये स्थानिवद्भावनिषेधस्य प्रयोजनत्वेन यदुक्तं शिण्ढी इति तदासत् इति अभिप्रैति। किमर्थं तदुदाहरणं सङ्गच्छते, तर्हि किम् उदाहरणं च अत्र सङ्गच्छते इति निरूप्यते अग्रे। यतः अत्र अनुस्वारस्य स्थानीभूतात् अचः पूर्वत्वाभावात् यः अकारः लुप्तः वर्तते तस्य स्थानिवद्भावः क्रियते। अचस्थाने तु आगतः अयम् आदेशः, परं निमित्तीकृत्य च आगतः, परन्तु अयम् अनुस्वारः न स्थानिभूतात् अचः पूर्वत्वेन दृष्टः। स्थानिनः सत्त्वकाले तत्र नकारः आसीत्, नकारस्य अनुस्वारः क्रियते, स च अनुस्वारः यः वर्तते स्थानिभूतात् अचः पूर्वत्वेन न दृष्टः। च स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य नकारस्यैव सत्त्वात्। नकारवृत्तिः यः स्थानिभूतात् अचः पूर्वत्वमिति धर्मः, तस्य नकारस्थानिके अनुस्वारे स्थानिवदादेशोऽनल्विधौ इति सूत्रेण अतिदिश्य स्थानिभूतादचः पूर्वत्वेन दृष्टस्य अनुस्वारस्य परसवर्णे कर्तव्ये अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवद्भावे प्राप्ते नपदान्तसूत्रेण तस्य निषेधो भवति इति वक्तुं शक्यम्। एवं च शिण्ढीत्युदाहरणप्रदर्शनं युक्तमेव इति चेत् न, तादृशसन्निवेशस्य स्थानिभूतादचः पूर्वत्वविशिष्टसन्निवेशस्य अतिदेशसहस्रेणापि अतिदेष्टुं न शक्यते। किञ्च स्थानिभूतात् च पूर्वत्वधर्मस्य अल्वृत्तिधर्मतया अनल्विधौ इति निषेधप्रवृत्त्या अनुस्वारे स्थानिभूताज् पूर्वत्वधर्मस्य अतिदेशो न सम्भवति। किञ्च वस्तुतः अत्र परसवर्णस्य प्राप्तिरेव नास्ति, यतः पूर्वत्रासिद्धेन स्थानिवत् इति वार्तिकस्य अवश्यम् आरम्भणीयत्वात् नपदान्तसूत्रे वरेयलोपस्वरभिन्नानां द्विर्वचनादीनां ग्रहणं प्रत्याख्यातम्। अनुस्वारस्यै परसवर्णः इत्यस्य च त्रैपादिकत्वात् तस्मिन् कर्तव्ये पूर्वत्रासिद्धेन स्थानिवदिति वार्तिकेन स्थानिवद्भावनिषेध एव प्रवर्तते इति चेत् न, तस्य प्रतिप्रसववार्तिकं वर्तते तस्य दोषसंयोगादिलोपणत्वलत्वनत्वेषु इति। तेन वार्तिकेन परसवर्णेन नत्वे कर्तव्ये स्थानिवद्भावनिषेधस्य प्रतिषेधात् परसवर्णेन नत्वे कर्तव्ये च स्थानिवद्भावप्राप्त्या यै परकत्वाभावात् श्नमः अकारेण व्यवधानात् नात्र परसवर्णस्यैव प्राप्तिः। तस्य दोषसंयोगादिलोपलत्वनत्वेषु इत्यस्मिन् वार्तिके नत्वपदेन येन केनापि शास्त्रेण प्रवर्तमानं नत्वं गृह्यते। न केवलं रसाभ्यां नोणसमानपदे इत्यधिकारीय शास्त्रैः प्रवर्तमानम्। अतः अनुस्वारसै परसवर्ण इति शास्त्रेण
परसवर्णत्वेनापिणत्व प्रवृत्तौ तद्वार्तिकेन स्थानिवद्भाव निषेधस्य प्रतिषेधो भवति। किंच भाष्य सम्मत सूत्रपाठे अनुस्वारसै परसवर्ण इति सूत्रोत्तरम् झलाम झश झशी झरो झरि सवर्णे इत्यनयोः पाठात् परसवर्ण दृष्ट्या जस्त्वलोपयो असिद्धत्वात् नकारात् परत्र शकारस्यैव सत्वात् परसवर्ण विधायक सूत्र दृष्ट्या तस्य यै प्रत्याहारानन्तर्भूतत्वात् नात्र परसवर्णस्य प्राप्तिः। अतः परसवर्णे कर्तव्य स्थानीयोद्भाव निषेधस्य नेदं प्रयोजनम्। एवं सति अस्य अपरं प्रयोजनं वक्तव्यं। तत् किम् इति चेत् पाद्धसति हरिद्धसति इत्यादौ पूर्वसवर्ण सिद्धिः झयोः अन्यतरस्याम् इति सूत्रेण प्राप्तपूर्वसवर्ण पूर्वसवर्ण एव अस्य प्रयोजनम् इति वक्तव्यं। पादयतेः क्विपि निलोपे क्विपः च लोपे पाद् हसति इति स्थिते तत्र पूर्वस्मात् विधौ पूर्वविधौ इति पञ्चमी समासे पूर्वस्मात् परस्य कार्ये कर्तव्य स्थानिवद्भावे प्राप्ते निलोपस्य स्थानिवद्भावमाधाय निचाव्यवधानात् पूर्वसवर्णे अप्राप्ते तस्मिन् कर्तव्ये स्थानिवद्भावः निषिध्यते नपदान्तसूत्रेण तेन पाद्धसति इति रूपसिद्धिः फलम्। एवं हरितमाचष्टे इत्यर्थे हरितशब्दात् आक्चक्षाणन्यन्त्यात् क्विपि हरिद्हसति इत्यत्र पूर्वसवर्णे हरिद्धसति इति रूपसिद्धिरपि फलमिति बोध्यम्। हरित् नमति इत्यत्र अनुनासिके कृते हरिन्नमति इति रूपसिद्धिश्च फलत्वेन बोध्या। उभयत्र निचः स्थानिवत्वे पूर्वसवर्णस्य अनुनासिकस्य प्राप्तिः न स्यात्। अनेन स्थानिवद्भावनिषेधात् तानि लक्ष्याणि सिद्ध्यन्ति। हरित् नमति इति तु पूर्वविधौ इत्यत्र पञ्चमी समास अनाश्रयेण पक्षे बोध्यम्। अथ अष्टम उदाहरणं दीर्घे कर्तव्ये च परनिमित्तजादेश न स्थानिवत् इत्यस्य प्रयोजनं तु प्रतिदीव्ना इत्यत्र दीर्घसिद्धिः। प्रतिदिवन् इत्यस्मात् प्रातिपदिका टा प्रत्यये कृते अल्लोपोण इति सूत्रेण अनहकारस्य लोपे प्रतिदिव्न आ इति जाते। हलिच इति सूत्रेण दीर्घे कर्तव्ये लुप्तस्यकारस्य स्थानिवद्भावाश्रयणात् हल्परकत्वाभावात् अकारेण व्यवधानात् यकारवकारान्तस्य धातु उपदायायिकः दीर्घः न स्यात् हलिच इति सूत्रेण। परन्तु दीर्घे कर्तव्ये स्थानिवद्भावनिषेधात् हल्परकत्वात् दीर्घप्रवृत्तौ न किञ्चित् बाधकं तेन प्रतिदीव्ना इत्यभीष्टं रूपं सिद्धं भवति। दीर्घे कर्तव्ये परनिमित्तजादेशस्य स्थानिवद्भावनिषेधस्य इदं प्रयोजनं प्रतिदीव्ना इति रूपसिद्धिः। अथ नवमम् उदाहरणं जस्त्वे कर्तव्ये च स्थानिवद्भावः प्रतिषिध्यते तस्प्रयोजनं तु ग्धिः इति रूपसिद्धिः। अद् धातोः क्तिन् प्रत्यये कृते बहुलं छन्दसि इति सूत्रेण अद् धातोः क्तिन् प्रत्ययो भवति स्त्रियां क्तिन् इति सूत्रेण क्तिन् प्रत्यये कृते बहुलं छन्दसि इति सूत्रेण अद् धातोः घस्लादेशे घस्ति इति जाते घसि भसोर् हली च इति सूत्रेण उपधालोपे घ्स् ति इति जाते झलो झलि इति सूत्रेण सकारस्य लोपे घ् ति इति जाते जशस्ततोर्धोर्धः इति सूत्रेण क्तिनः तकारस्य धत्वे घ् धि इति जाते झलां झश् झषि इति सूत्रेण घस्य जस्त्वेन गत्वे घि हि इति रूपं सम्पन्नम्। अत्र घस्य जस्त्वेन गत्वे कर्तव्ये उपधायाः अकारलोपस्य स्थानिवद्भाव प्रतिषेधात् जस् परकत्वात् जस्त्वेन गत्वं सिद्धं भवति। अन्यथा अकारस्य स्थानिवद्भावे सति अकारेण व्यवधानात् जस् परकत्वाभावात् आदेशभूतस्य घकारस्य तदवयवस्य घकारस्य जस्त्वेन घकारो न स्यात् इग्धिः इति रूपं न सिद्ध्येत्। अतः जस्त्वे कर्तव्ये स्थानिवद्भावप्रतिषेधस्य प्रयोजनम् इग्धिः इति रूपम्। अथ दशमम् उदाहरणं चर्त्वे च कर्तव्ये परनिमित्तजादेशस्य स्थानिवद्भावप्रतिषेधो भवति तेन जक्षतुः इति रूपं सिद्ध्यति। अद् धातोः लिठि प्रथमपुरुषद्विवचने लिटः अतुसादेशे कृते अद् धातोः लिट्यन्यतरस्याम् इति सूत्रेण विकल्पेन घस्लादेशे घस् अतुस् इति जाते द्वित्वे आद्यस्य अलः शेषे घघस् अतुस् इति जाते शासिवसि घसीनाञ्च इति सूत्रेण उपधायाः लोपे गघ्स् अतुस् इति जाते खरिच इति सूत्रेण उत्तरखण्डस्य घस्य चर्त्वेन ककारे अभ्यासस्य घकारस्य कुहोश्चुः इति सूत्रेण चुत्वेन झकारे अभ्यासे चर्च इति सूत्रेण अभ्यासस्य घकारस्य कुहोश्चुः इति सूत्रेण चुत्वेन झकारे अभ्यासे चर्च इति सूत्रेण झकारस्य जस्त्वेन झकारे जक्स् अतुस् इति जाते षत्वे
ऋत्वे विसर्गे च कृते जक्षतुः इति रूपम्। अत्र उत्तराखण्डस्य घस्य चर्त्वे कर्तव्ये लुप्तस्य उपदाय हकारस्य स्थानिवद्भावे कृते सति अत्र खर्परकत्वाभावात् घकारस्य चर्त्वेन जकारादेशो नस्य ककारादेशो न स्यात् घकारस्य। अतः अनेन सूत्रेण स्थानिवद्भाव प्रतिषेधे खर्परकत्वात् घकारस्य चर्त्वेन ककारे सति जक्षतुः इति रूपसिद्धिः भवति। अतः एतेषु विधिषु कर्तव्येषु स्थानिवद्भाव प्रतिषिध्यते अनेन सूत्रेण इति सर्वेषाम् उदाहरणानां प्रदर्शनम् अत्र दत्तम्।